ನಮಸ್ಕಾರ ಭಕ್ತರೇ, ಇವತ್ತಿನ ದಿನ ತುಂಬಾ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ಏಕೆಂದರೆ ಇವತ್ತು ಸಿದ್ಧಿಯೋಗದ ಕೊನೆಯ ಶ್ರಾವಣ ಬುಧವಾರ. ಈ ಅದ್ಭುತ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ದಿನ ನಾವು ಶ್ರೀ ಗಣೇಶ ದೇವರೇ ಹೇಳಿರುವ ಶ್ರೀ ಗಣೇಶ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪೂರ್ತಿ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಜೀವನ ಪೂರ್ತಿ ಸುಖ ದೊರೆಯುತ್ತದೆ. ಇದನ್ನು ಮಂತ್ರದಲ್ಲಿ ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಎಂದು ಹೇಳಲಾಗಿದೆ. ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ಸಿಗುತ್ತದೆ. ನಿಶ್ಚಿತವಾಗಿ ಧನ ಲಾಭವಾಗುತ್ತದೆ ಮತ್ತು ಧಾನ್ಯದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ. ನಿಶ್ಚಿತವಾಗಿ ಎಂದರೆ ಖಂಡಿತವಾಗಿ ಎಂದು ಅರ್ಥ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಯಾರನ್ನು ಸಾಧು ಎಂದು ತಿಳಿದುಕೊಳ್ಳಬೇಕೆಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರೇ ಹೇಳುತ್ತಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಅಪಿ ಚೇತ್ ಸುದುರಾಚಾರೋ ಭಜತೆ ಮಾಮನನ್ಯಭಾಕ್ ಸಾಧುರೇವ ಸಮಂತವ್ಯಃ ಸಮ್ಯಗ್ ವ್ಯವಸಿತೋ ಹಿ ಸಹ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಅತ್ಯಂತ ದುರಾಚಾರಿಯಾದರೂ ಸಹ ಅನನ್ಯ ಭಕ್ತಿಯಿಂದ ನನ್ನನ್ನು ಭಜಿಸಿದರೆ ಅವನು ಸಾಧುವೆಂದು ತಿಳಿಯಬೇಕು. ಯಾಕೆಂದರೆ ಅವನು ಒಳ್ಳೆಯ ಮಾರ್ಗವನ್ನು ಹೊಂದಿದವನಾಗಿರುತ್ತಾನೆ ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ "ಕಾಪಾಡಿ ತಂದೆ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಧನಧಾನ್ಯಾದಿಕಂ ಸರ್ವಂ ಲಭತೆ ತೇನ ನಿಶ್ಚಿತಂ. भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्या पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। धनधान्यादिकं सर्वं लभते तेन निश्चितम्।